ओम नमो भगवते वासुदेवाय। श्रीमद्वाल्मीकिरामायणम् आरण्यकाण्डम् अष्टमः सर्गः। सुतीक्ष्णाभ्यनुज्ञा। रामस्तु सह सौमित्रिः सुतीक्ष्णेनाभिपूजितः परिणाम्य निशां तत्र प्रभाते प्रत्यबुध्यत। उत्थाय तु यथा कालं राघवः सह सीतया उपास्पृशः सुशीतेन जलेनोत्पलगन्धिनाम् अततेऽग्निं सुरांश्चैव वैदेही रामलक्ष्मणौ कल्यं विधिवदप्यर्च्य तपस्वी शरणे वने। उदयन्तं दिनकरं दृष्ट्वा विगतकल्मषाः सुतीक्ष्णम् अभिगम्येदं श्लक्ष्णं वचनमब्रुवन्। सुघोषिता स्म भगवन् त्वया पूज्येन पूजिताः आपृच्छाम प्रयास्यामः मुनयस्त्वरयन्ति नः। त्वरामहे वयं द्रष्टुं कृष्णमाश्रममण्डलं ऋषीणां पुण्यशीलानां दण्डकारण्यवासिनाम् अभ्यनुज्ञातुमिच्छामः सहैर्मुनिपुङ्गवैः धर्मनित्यैस्तपोदान्तैः भिषिकैरिव पावकैः अविशह्यातपो यावन् सूर्यो नातिविराजते। अमार्गेणागतां लक्ष्मीं प्राप्येवान्वयवर्जितः तावदिच्छामहे गन्तुम् इत्युक्त्वा चरणौ मुनेः भवन्ते सह सौमित्रिः सीतया सह राघवः। तौ संस्पृशन्तौ चरणौ उत्थाप्य मुनिपुङ्गवः गाढमालिङ्ग्य सस्नेहम् इदं वचनमब्रवीत्। अरिष्टं गच्छ पन्तानं रामसौमित्रिणा सह सीतया चानया सार्धं चाययेवानुवृत्तया। पश्याश्रमपदं रम्यं दण्डकारण्यवासिनां येषां तपस्विनां वीर तपसा भावितात्मनां। सभ्राज्यफलमूलानि पुष्पितानि वनानि च प्रशान्तमृगयूतानि शान्तपक्षिगणानि च पुल्लपङ्कजषण्डानि प्रसन्नसलिलानि च कारण्डवविकीर्णानि ताटकानि सरांसि च द्रक्ष्यसे दृष्टिरम्यानि गिरिप्रस्रवणानि च रमणीयान्यरण्यानि मयूराभिरुतानि च। गम्यतां वत्स सौमित्रे भवानपि च गच्छतु आगन्तव्यं त्वया तात पुनरेवाश्रमं मम। एवमुक्तस्तदेत्युक्त्वा काकुत्स्थः सह लक्ष्मणः प्रदक्षिणं मुनिं कृत्वा प्रस्थातुमुपचक्रमे। ततः शुभतरे तूणी धनुषी चायते क्षणा ददौ सीता तयोर्भ्राद्रः खड्गौ च विमलौ ततः। आबत्य च शुभे तूणी चापौ चादाय सस्वनं निष्क्रान्तावाश्रमात् गन्तुम् उपौ तौ रामलक्ष्मणौ। श्रीमन्तौ रूपसम्पन्नौ दीप्यमानौ स्वतेजसां प्रस्थितौ धृतचापौ तौ सीतया सह राघवौ। इत्यार्षे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये चतुर्विंशतिसहस्रिकायां संहितायाम् आरण्यकाण्डे सुतीक्ष्णाभ्यनुज्ञा नाम अष्टमः सर्गः। श्रीदाशरथाय विद्महे सीतावल्लभाय धीमहि तन्नो राम प्रचोदयात्।
जानकीकान्तस्मरणं जय जय राम राम।